श्रीलक्ष्मीनरसिंहमन्त्र राजपथस्तोत्रं श्रीपार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्यानां गुह्यमेव च ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभं श्रीईश्वर उवाच उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् वृत्तोत्पुल्लं विशालाक्षं विपक्षयदीक्षितं निनादतनस्तविश्वाण्डं विष्णुं बुग्रं नमाम्यहं सर्वरैवद्यतां प्राप्तं सबलौघौदिते सुतं नकाग्रैशकलिचक्रे ह्यस्तं वीरं नमाम्यहं पदावष्टाब्दपातालं मूर्धाविष्टा त्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहम् ज्योतिषुर्केन्दुनक्षत्र ज्वलनादीननुक्रमात् ज्वलन्ती तेजसा यस्य तं ज्वलन्तं नमाम्यहं सर्वैरिन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा योजानाति नमामामामामामामामामामामाद्यं तमहं सर्वतोमुखं नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महाशटं महाद्रंश्रं तं नरसिंहं नमाम्यहम् यन्नामस्मरणे अद्भितभूतवेतालराक्षसाः रोगाद्याद्यश्च प्रणश्यन्ति भीषणं तं नमाम्यहं सर्वोपियं यं समाश्रित्य सकलं भद्रमश्नुते श्रीया च भद्रयाजुष्टः यस्तं भद्र नमाम्यहं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगुणान्वितं भक्तानां नाशयेद्यस्तु मृत्यु मृत्युं नमाम्यहम् नमस्कारात्मकं यस्मै हि विधायात्मा निवेदनं त्यत्यदुः कोकिल किलान् कामान् अश्नुते तं नमाम्यहं दासभूता स्वतः सर्वे यात्मानं परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहं शङ्करेणादरात् प्रोक्तं पदानां तत्त्वनिर्णयं त्रिसन्द्यम्यः पठेत्तस्य श्रीविद्यायुश्च वर्धते ಯದಕ್ಷರ ಪದಭ್ರಷ್ಟ ಮಾತ್ರ ಹೀನಂಚ ನರಸಿಂಹ ನಮೋ ಸುತೆ ಸದ್ಗುರುಚರಣರ್ಪಣಮಸ್ತು ಶ್ರೀಲಕ್ಷ್ಮೀನರಸಿಂಹರಾಜಪದ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಈ ಶ್ಲೋಕ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದ ಪಕ್ಷದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಮತ್ತೆ ಶೇರ್ ಮಾಡಿ ಮತ್ತೆ ಈ ಚಾನೆಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರಿಬಿಡಿ ಧನ್ಯವಾದಗಳು